श्रीरंगवीर रघुपुंग भवेदमौली गुरुवेडतेन्द्र करुणा परिणाम बोधम शेषाचले सुचिरबोधित छात्र बृंदम शेषाद्रिनाथ गुरुवर्यमहं प्रपद्ये। सभायै नमः। यः जन्माद्यधिकरणे जन्मादयः विशेषणत्वेन ब्रह्म न लक्ष्यन्ति तथैव उपलक्षणत्वेन न लक्षयन्ति इति पूर्वपक्षिभिः प्रतिपादितम्। अतः न लक्षणतः प्रतिपत्तुं न शक्यते इति पूर्वपक्षिभिः उक्तम्। एवं प्राप्ते अभिधीयते इति सिद्धान्तः उपस्थाप्यते। एवं प्राप्ते अभिधीयते जगत्सृष्टिस्थितिप्रलयैः उपलक्षणभूतैः ब्रह्म प्रतिपत्तुं शक्यते। विशेषणत्वेन ब्रह्म न लक्षयन्ति इत्युक्तम्। उपलक्षणत्वेन ब्रह्म न लक्षयन्ति जन्मादयः इत्यपि प्रतिपादितम्। प्रथमं तत्र पूर्वपक्षद्वयम् उक्तम्। उपलक्षणत्वेन इत्यत्र आकारान्तर अप्रतिपत्तेः ब्रह्म अप्रतिपत्तिः इति प्रतिपादितम्। एवमेव जन्मादयः विशेषणत्वेन ब्रह्म न लक्षयन्ति इति प्रतिपादितम्। तत्र प्रथमपूर्वपक्षः आसीत् विशेषणत्वेन ब्रह्म न लक्षयन्ति इति। द्वितीयः पूर्वपक्षः अस्ति उपलक्षणत्वेन ब्रह्म न लक्षयन्ति इति। द्वितीयपूर्वपक्षस्य खण्डनम् अत्र आदौ क्रियते। जगत्सृष्टिस्थितिप्रलयैः उपलक्षणभूतैः ब्रह्म प्रतिपत्तुं शक्यते सिद्धान्तः उच्यते। द्वितीयस्य पूर्वपक्षस्य सिद्धान्तः प्रथमम् उच्यते। एवं प्रश्नः अपि भवति। पूर्वपक्षिभिः यं क्रमम् आश्रित्य उक्तं तदनुसृत्यैव खलु सिद्धान्तः उपस्थातव्यः। द्वितीयपूर्वपक्षस्य आदौ खण्डनं किमर्थम् इति प्रश्नः अस्ति। तस्य समाधानमपि उक्तमस्ति व्याख्याने। जगत्सृष्टिस्थितिप्रलयैः उपलक्षणभूतैः ब्रह्म प्रतिपत्तुं शक्यते। परं तत्र पूर्वपक्षिणः आकारान्तर अप्रतिपत्तेः इत्येव खलु पूर्वपक्षं कृतवन्तः। आकारत्रयम् अपेक्षते। पूर्वप्रतिपन्न आकारः, उपलक्षण आकारः, उपलक्ष्य आकारः इति आकारत्रयं खलु अपेक्षते इत्युक्तम्। पूर्वप्रतिपन्न आकार अभावात् जन्मादयः उपलक्षणत्वेन ब्रह्म न लक्षयन्ति इति प्रतिपादितं खलु। इदानीं पूर्वप्रतिपन्न आकारः कः तत्र? तत्र उच्यते उपलक्षण उपलक्ष्य आकार व्यतिरिक्त तदपेक्षया व्यतिरिक्त आकारान्तर अप्रतिपत्तेः ब्रह्म अति अप्रतिपत्तिः इति नैव वक्तव्यम्। उपलक्षणं किम्, उपलक्ष्यं किं, पूर्वप्रतिपन्न आकारः कः इति प्रतिपाद्यते अत्र सिद्धान्तिना। उपलक्ष्यं किम्? अनवधिकातिशयं बृहत् ब्रह्मणं च बृहतेर्धातोः तदर्थत्वात् तद् उपलक्षणभूताश्च जगज्जन्मस्थितिलयाः यतः येन यत् इति प्रसिद्धवन्निर्देशेन
यथा प्रसिद्धि जन्मादिकारणम् अनूद्यते इति। जगत्सृष्टिस्थितिप्रलयैः प्रथमं सिद्धान्ते उपलक्षणेन ब्रह्म कीदृशम् इति ज्ञायते। ब्रह्मणः ज्ञानं नास्ति, इतः परमेव ब्रह्मणः ज्ञानं भवति इत्येव खलु तत्र उक्तम्। उपलक्षणेन ब्रह्म इत्थं भूतं ब्रह्म इत्युच्यते। प्रथमं कथं जगत्सृष्टिस्थितिप्रलयैः उपलक्षणभूतैः ब्रह्म प्रतिपत्तुं शक्यते। उपलक्षणं किम् इति चेत् तत्र उच्यते उपलक्ष्यं हि उपलक्ष्यं लक्ष्यं ब्रह्म। लक्षणं किम्? तत्र जगतः सृष्टिस्थितिप्रलयकर्ता, जगतः सृष्टिस्थितिप्रलयकर्तृत्वं ब्रह्मणः लक्षणम् इत्युच्यते। उपलक्ष्यं कथमस्ति? उपलक्ष्यं नाम किम्? उपलक्षणेन यद्वस्तु प्रतीयते तद्वस्तु उपलक्ष्यम् इत्युच्यते। उपलक्षणं यस्य वस्तुनः लक्षणम् उच्यते तद्वस्तु लक्ष्यमित्यपि वदति, लक्ष्यमिति वदति। अतः उपलक्षणेन यद्वस्तु निरूप्यते तद्वस्तु उपलक्ष्यम्। अस्य उपलक्ष्यभूतस्य ब्रह्मणः स्वरूपमुच्यते अनवधिकातिशयं बृहत् इति। बृहत् इत्यस्य बृहत् ब्रह्मणम् इति शब्दैः व्यवह्रियते। बृहत् इति चेत् स्वाभाविकेन स्वभावतया अत्यन्तं बृहत् इत्यर्थः। तादृशं ब्रह्म ब्रह्मणं च स्वरूपेण बृहत् इति बृहत् शब्देन उच्यते। ब्रह्मणं नाम कल्याणगुणैः अत्यन्तं श्रेष्ठभूतं वस्तु इति उच्यते। बृहत् शब्दस्य ब्रह्मणः स्वरूपं बृहत्, ब्रह्मण शब्दस्य कल्याणगुणैः अत्यन्तं श्रेष्ठभूतम् इत्थं भूतं ब्रह्म इत्युच्यते। अवगम्यते वा? एवम्। आम्। ब्रह्मणं च कथम् इति चेत् बृहत् बृहत् शब्दस्य स्वरूपेण बृहत्, ब्रह्मण शब्दस्य कल्याणगुणैः अनवधिकातिशयं बृहत् इति ज्ञायते। एवम्। तत् कथं ज्ञायते इति चेत् बृहतेर्धातोः तदर्थत्वात्। बृहति इति यः धातुः अस्ति तस्य धातोः अयमर्थः। अतः तद् उपलक्षणभूताश्च तत् प्रतिपादयितुं यानि उपलक्षणानि अत्र प्रवृत्तानि सन्ति जगज्जन्मस्थितिलयरूपाणि, तत् कथं ज्ञायते? यतः येन यत् इति प्रसिद्धवन्निर्देशेन ज्ञायते। श्रुतिवाक्यं कथमस्ति? यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति इति अस्ति। यतो वा इमानि भूतानि जायन्ते इत्यत्र यत्, येन जातानि जीवन्ति इत्यत्र येन, यत् प्रयन्ति अभिसंविशन्ति इत्यत्र यत्। यतः येन यत् इति प्रसिद्धवन्निर्देशेन यथा प्रसिद्धि जन्मादिकारणम् अनूद्यते। प्रसिद्धवन्निर्देशो नाम पूर्वमेव प्रसिद्धतया प्रतिपादितत्वात् यथा प्रसिद्धि पूर्वं श्रुतिवाक्यैः यथा प्रसिद्धिः प्रतिपादिता तथैव जगज्जन्मादिकारणम् अनूद्यते। तथैव जगज्जन्मादिकारणं
जगज्जन्मादिकारणविषये अनुवादः क्रियते इत्यर्थः। इदम् एकं श्रुतिवाक्यं, यतो वा इमानि भूतानि जायन्ते इति एकं श्रुतिवाक्यम्। एवमेव प्रसिद्धिर्वर्तते, सदैव सौम्येदमग्र आसीत् एकमेवाद्वितीयं तदैक्षत बहुस्यां प्रजायेति तत्तेजो असृजत इति एकस्यैव शब्दवाच्यस्य निमित्त उपादानकारणत्वेन तत्र कथं श्रुतिवाक्यं किमस्ति? सदैव सौम्येदमग्र आसीत् एकमेवाद्वितीयम् इत्यस्ति। इदं परिदृश्यमानं चेतनाचेतनात्मकं जगत् सृष्टेः प्राक्, अर्थात् सृष्टेः प्राक् प्रलयानन्तरम् इत्यर्थः। सृष्टेः प्राक् सदैव आसीत्, अद्वितीयम् आसीत्, एकमेव आसीत् इति प्रतिपादितम्। अद्वितीयम् आसीत् इत्यस्य नियतान्तररहितम् आसीत् इत्यर्थः, अधिष्ठात्रान्तररहितम् आसीत् इत्यर्थः। अतः सदैव सौम्ये इदमग्र आसीत् एकमेवाद्वितीयम्। इदं सृष्टेः प्राक् परिदृश्यमानं चेतनाचेतनात्मकं जगत् अग्रे सृष्टेः प्राक् सदैव आसीत्, एकमेव आसीत्, अद्वितीयम् आसीत्। तदैक्षत, तद्ब्रह्म ऐक्षत। कथम्? अहं बहुस्यां प्रजायेय इति। तत्तेजो असृजत इति संकल्पं कृत्वा तत् ब्रह्म तेजः असृजत इति एकस्यैव। सन्देहः अस्ति वा? न न एवम्। इति एकस्यैव सच्छब्दवाच्यस्य ब्रह्मणः निमित्त उपादानरूप कारणत्वेन तत्र प्रतिपादनमस्ति। एकस्मिन्नेव श्रुतिवाक्ये निमित्तकारणत्वमपि तत्र उक्तम्। हम्म, अद्वितीयम् इत्यनेन पदेन हम्म, एकमेव आसीत्, सदैव आसीत् इत्यनेन पदे इति एताभ्यां द्वाभ्यां पदाभ्याम् उपादानकारणत्वमपि तत्र प्रतिपादितम्। एवम्। अवगतं वा? एवं तदपि सत् शब्द। हाँ। तदपि सदैव सौम्येदमग्र आसीत् एकमेवाद्वितीयम् इति उपादानतां प्रतिपाद्य अद्वितीयम् इति अधिष्ठात्रन्तरं प्रतिपाद्य तदैक्षत बहुस्यां प्रजायेय इति तत्तेजो असृजत इति एकस्यैव प्रतिपादनात्। एकस्यां श्रुतौ सदैव सौम्ये इदमग्र आसीत् एकमेवाद्वितीयम् इति उपादानत्वं प्रतिपादितम्। अद्वितीयम् इति अधिष्ठात्रन्तरं प्रतिषिध्य इत्युक्तौ अन्यः अधिष्ठाता एतस्य अपेक्षया अन्यः अधिष्ठाता नास्ति इति अधिष्ठान्तरन्तरं प्रतिषिध्य निमित्तकारणं भूतः अन्यः न भवति इत्यपि उक्त्वा तदैक्षत बहुस्यां प्रजायेय तत्तेजो असृजते इति एकस्यैव ब्रह्मणः प्रतिपादनात्। तस्मात् यन्मूलाः जगज्जन्मस्थितिलयाः तद्ब्रह्मेति जगज्जन्मस्थितिलयाः स्वनिमित्त उपादानभूतं वस्तु ब्रह्म इति लक्षयन्ति। अतः यन्मूलाः सन्मूलाः सौम्येमाः सर्वाः प्रजाः सदायतनाः सत्प्रतिष्ठिताः इत्यस्ति। अतः यन्मूलाः ब्रह्ममूलाः जगज्जन्मस्थितिलयाः तद्ब्रह्म जन्मस्थितिलयाः स्वनिमित्त उपादानभूतं वस्तु ब्रह्मेति लक्षयन्ति। जगज्जन्मादयः स्वनिमित्त जगज्जन्मादीनाम् उपादानकारणत्वं ब्रह्म, जगज्जन्मादीनां निमित्तकारणत्वं ब्रह्म इति स्वनिमित्त उपादानभूतं वस्तु ब्रह्मेति लक्षयन्ति। जगन्निमित्त उपादानता क्षिप्त सर्वज्ञत्व सत्यसंकल्पत्व विचित्र शक्तित्वाद्य आकार बृहत्वेन प्रतिपन्नं ब्रह्मेति च जगज्जन्मादीनां तथा प्रतिपन्नस्य लक्षणत्वेन च आकारांतर प्रतिपत्तिरूप अनुपपत्तिः न आकारांतर प्रतिपत्तिरूप अनुपपत्तिः इति उक्तम्। अतः जगज्जन्म जगन्निमित्त उपादानता क्षिप्त लोकस्य
अस्य लोकस्य निमित्तकारणभूतम् उपादानकारणभूतं ब्रह्म इति वक्तुम् अवश्यं वक्तव्यमस्ति। हम्म। कथं सर्वज्ञत्वं सत्यसङ्कल्पत्वं विचित्रशक्तित्वादि अस्य सर्वज्ञत्वं सम्भवति, सत्यसङ्कल्पत्वमपि अस्ति। सत्यसङ्कल्पत्वं नाम अप्रतिहतसङ्कल्पः इत्यर्थः। अस्माभिरपि सङ्कल्पः क्रियते, स च सङ्कल्पः प्रतिहतसङ्कल्पः, तत्र हम्म। अवरोधः भवति। हम्म। तस्य सङ्कल्पे तावत् तस्य सङ्कल्पस्तावत् अप्रतिहतः सङ्कल्पः। विचित्रशक्तित्वं विचित्रशक्तिरस्ति। ईदृश गर्भ जन्म जरा मरण यातना रूप दुःखमयं जगत् भगवान् सृजति, अतः हम्म। तस्य विचित्र शक्तित्वं वर्तते। आकार बृहत्वेन ब्रह्म प्रतिपन्नम्, अतः स्वरूपेण बृहत् गुणैश्च बृहत् इति बृह बृही वृद्धौ इति बृह बृह बृही वृद्धौ इति धातोः प्रातिपदिकसंज्ञा। हाँ, एवं। यस। अतः बृहतेर् धातोः श्रवणात् हम्म। ब्रह्मणः पूर्वप्रतिपन्न आकारः अस्ति एव। तथा प्रतिपन्नस्य तत्र पूर्वप्रतिपन्न आकारत्वेन पूर्व आकारान्तर प्रतीतेः ब्रह्मणः जन्मादीनां लक्षणत्वेन आकारान्तर अप्रतिपत्तिरूपा अनुपपत्तिः न भवति। पूर्वपक्षिभिः यदुक्तं पूर्वप्रतिपन्न आकारः नास्ति इति, स च आकारान्तर अप्रतिपत्तिः न भवति इत्यर्थः। जगज्जन्मादीनां विशेषणतया लक्षणत्वेपि न कश्चित् दोषः। इदानीम् उपलक्षणत्वेन जन्मादयः ब्रह्म लक्षयन्ति इति प्रतिपादितम्। इदानीं प्रथमः पूर्वपक्षः आसीत् खलु, विशेषणत्वेन ब्रह्म न लक्षयन्ति इति। तस्य समाधानम् उच्यते जगज्जन्मादीनां विशेषणतया लक्षणत्वेपि न कश्चित् दोषः। तैः किमुक्तं? विशेषणबहुत्वात् विशेष्यस्यापि बहुत्वं प्रतीयते, अतः जन्मादयः विशेषणत्वेन ब्रह्म न लक्षयन्ति इति प्रतिपादितम्। तत्र खण्डनं क्रियते। लक्षणभूतान्यपि विशेषणानि स्वविरोधि व्यावृत्तं वस्तु लक्षयन्ति। अज्ञातस्वरूपे वस्तुनि एकस्मिन् लिलक्षयिषितेऽपि परस्पर विरोध्य अनेक विशेषण लक्षणत्वं न भेदम् आपादयति। विशेषणानाम् एकाश्रयतया प्रतीतेः एकस्मिन्नेव उपसंहारात् खण्डत्वादयस्तु विरोधादेव गोव्यक्तिभेदम् आपादयन्ति। अत्र तु कालभेदेन जन्मादीनां न विरोधः। अत्र उच्यते जगज्जन्मादीनां विशेषणतया लक्षणत्वेपि न कश्चित् दोषः। इदानीं जन्मादयः विशेषणत्वेन ब्रह्म लक्षयन्ति, तत्र दोषः नास्ति। कथं? लक्षणभूतान्यपि विशेषणानि लक्षणत्वेन प्रतिपादितानि विशेषणानि स्वविरोधि व्यावृत्तं वस्तु लक्षयन्ति। तेषां विरोधित्वेन यानि वस्तूनि सन्ति, विशेष्यभूतानि वस्तूनि सन्ति, तानि वस्तूनि अवश्यं लक्षयन्ति एव। कथम्? अज्ञातस्वरूपे एकस्मिन् वस्तुनि लिलक्षयिषितेऽपि एन्ते वै याररिवारु। एकैव निमेषः। अज्ञातस्वरूपे एकस्मिन् वस्तुनि लिलक्षयिषितेऽपि
परस्पर अविरोधि अनेक विशेषण लक्षणत्वं न भेदम् आपादयति अज्ञातस्वरूपे एकस्मिन् वस्तुनि मया तावत् वस्तुनः स्वरूपं न ज्ञायते इति स्वीक्रियताम् तद्वस्तु किम् इत्येव अहं न जानामि तस्मिन् समये एकं लक्षणं स्वीकृत्य तस्य वस्तुनः स्वरूपं वक्तव्यम् अस्ति तत् कथं वक्तव्यम् परस्पर अविरोधि अनेक विशेषण लक्षणत्वं न भेदम् आपादयति विशेषणेषु विरोधः नास्ति चेत् लक्षणं वक्तुं शक्यते एव परस्पर विरोधः अस्ति चेत् लक्षणं वक्तुं न शक्यते अग्नेः स्वरूपं किम् शीतोष्णस्वभावः इति अस्माभिः यदि उच्येत तथा सति विरोधः शैत्यम् औष्ण्यम् उभयं मिलित्वा एकत्र न भवति सत्यं खलु एवं कुतः परस्परविरोधात् एवं यदि परस्परविरोधः नास्ति तर्हि बहूनि विशेषणानि एकत्र पर्यवसाने भवन्ति खलु पर्यवसन्ति हाँ खलु हाँ बहूनि विशेषणानि सन्ति इति स्वीक्रियताम् इदानीं श्रीकान्तः अस्ति हाँ अयं श्रीकान्तः हाँ काञ्चीपुरस्थः हाँ अयं श्रीकान्तः कुटुम्बवासिनः हाँ अयं श्रीकान्तः मधुरान्तकं कलाशालायाः अध्यापकः एवं अयं श्रीकान्तः अध्यापकः अयं श्रीकान्तः वेदान्ती हम्म, अयं श्रीकान्तः उपन्यासः हम्म, अयं श्रीकान्तः स्वामिनः शिष्यभूतः स्वामिनः सुहृद्भूतः एवं बहवः बहूनि विशेषणानि इदानीं प्रतिपादितानि हाँ, केवल एक एतेषां सर्वेषां विशेषणानां हाँ, एकस्मिन् श्रीकान्ते पर्यवसानं भवत्येव सत्यं कुतः विरोधाभावात् हाँ एवं यदि विरोधः अस्ति तदानीं तावत् बहूनां विशेषणानां पर्यवसानम् एकत्र न भवति विरोधः नास्ति चेत् पर्यवसाने कः क्लेशः अवगतं खलु हाँ अज्ञात हाँ पश्यन्तु हाँ विशेषणानाम् एकाश्रयतया प्रतीतेः प्रतीति एकस्मिन्नेव एकस्मिन् उपसंहारात् उपसंहरतः इदानीम् एकस्य वस्तुनः अनेन एतानि विशेषणानि सम्भवन्ति इदानीम् अत एव अस्माभिः उक्तं हम्म, देवरत्तः श्यामो युवा लोहिताक्ष समपरिमाणः इति हाँ प्रतिपादितं हाँ देवरत्ते परस्पर अविरोध अविरोधभूतानि विशेषणानि सम्भवन्त्येव एवं वक्तुं शक्यते वा यदि श्यामत्वम् अस्ति अतः युवत्वं न भवति हाँ युवत्वम् अस्ति लोहिताक्षत्वं न भवति हाँ लोहिताक्षत्वम् अस्ति समपरिमाणत्वं न भवति इति वक्तुं शक्यते वा न शक्यते कुतः विरोधाभावात् विरोधभावात् एव श्यामत्वं युवत्वं युवत् लोहिताक्षत्वं समपरिमाणत्वं इत्येवं रूप चतुर्णामपि विशेषणानां हम्म एकस्मिन् पर्यवसानं भवत्येव कुतः विरोधाभावात् हाँ परस्परविरोधाभावात् एवं श्यामत्व युवत्वयोः सम्बन्धमेव नास्ति श्यामत्वम् इति यद् विशेषणमस्ति तद् वर्णः युवत्वम् इति यदि विशेषणमस्ति युवा इति यद् उच्यते तत् तावत् पर्वम् एवं खलु एवं लोहिताक्षत्वं नाम नेत्रे अस्ति हाँ समपरिमाणत्वं सम्पूर्णशरीरे वर्तते एवं अतः एतेषां चतुर्णामपि परस्परविरोधः नास्त्येव
नास्ति। यथा एतेषां चतुर्णां परस्परविरोधाभावात् हाँ। एकस्मिन् देवदत्ते पर्यवसानं भवति तथैव सृष्टिस्थितिप्रलयरूपविशेषणानां त्रयाणामपि एकस्मिन् ब्रह्मणि पर्यवसानं भवत्येव। हम्म। कुतः? खलु एवं। विरोधाभावात्। एवं। तर्हि खण्डत्वादीनां कथम् इत्युक्तौ खण्डत्वादयस्तु खण्डोमुण्डपूर्णशृङ्गो गौः इत्यत्र तावत् तत्र विरोधः वर्तते। खण्डत्वम् अस्ति चेत् मुण्डत्वं न भवति, मुण्डत्वम् अस्ति चेत् पूर्णशृङ्गत्वं न भवति। हम्म। यथा पूर्णशृङ्गत्वं वर्तते तदानीं तावत् खण्डत्वं मुण्डत्वयोः अभावः एव। त्रयाणां परस्परविरोधः। एवं। सत्यं। अतः तत्र गोव्यक्तिभेदम् आपादयन्ति। देवदत्ते तावत् तथा भेदः नास्ति, विरोधः नास्ति। देवदत्तश्यामो युवा लोहिताक्षसमपरिमाणः इत्यत्र हाँ। विरोधाभावात् यथा ऐक्यं प्रतीतम् एकस्मिन्नेव वस्तुनि चतुर्णामपि विशेषणानां तथैव विरोधाभावात् जगज्जन्मस्थिति लय रूप त्रयाणामपि विशेषणानाम् एकस्मिन् ब्रह्मणि पर्यवसानं भवति विरोधाभावात्। भवद्भिः यः दृष्टान्तः प्रदर्शितः पूर्वपक्षिभिः तत्र तावत् खण्डोमुण्डपूर्णशृङ्गो गौः इत्यत्र विरोधः वर्तते। विरोधात् खण्डत्वादयस्तु विरोधादेव गोव्यक्तिभेदम् आपादयन्ति। हाँ। अत्र तु कालभेद भोः अत्रापि परस्परविरोधः वर्तते इति पूर्वपक्षः। पुनः हाँ। यदा सृष्टिं करोति तदानीं स्थित्यभावः लयाभावः, यदा ओके। स्थितिं करोति तदानीं सृष्टिभावः लयाभावः, यदा लयं एवं। करोति तदानीं हाँ। सृष्टिभावः स्थित्यभावः इति एवं एवं। कालभेदेन जन्मादीनां न विरोधः। हाँ। एकस्मिन्नेव समये सृष्टिस्थितिप्रलयानि कुर्वन्ति वा भगवान्? हाँ। न। अयं समयः सृष्टिसमयः, हाँ। अयं समयः स्थितिसमयः समयः। एवं। यदा सृष्टिं करोति तदानीं हम्म। सृष्टिकार्याणि कुर्वन्ति, हाँ। यदा एवं। सृष्टिसमयः तदानीं सृष्टिकार्याणि कुर्वन्ति, हाँ। यदा तु लयसमयः तदानीं लय लयमेव सम। कुर्वन्ति। एवं। अतः परस्परविरोधाभावात् त्रयाणामपि विशेषणानाम् एकस्मिन् ब्रह्मणि पर्यवसानम् अस्माभिः कर्तुं शक्यते। एवं। अतः जन्मादयः विशेषणत्वेन ब्रह्म लक्षयन्ति। खलु। यतो वा इमानि भूतानि जायन्ते इत्यादि कारणवाक्येन प्रतिपन्नस्य जगज्जन्मादिकारणस्य ब्रह्मणः सकलेतरव्यावृत्तं स्वरूपम् अभिधीयते। सत्यं ज्ञानम् अनन्तं ब्रह्म इति। तत्र सत्यपदं निरूपाधिकसत्तायोगी ब्रह्म आह। तेन विकारास्पदम् अचेतनं तत्संसृष्टश्चेतनश्च व्यावृतः। नामांतर भजनार्ह अवस्थांतर योगेन तयोः निरूपारिक सत्तायोः सत्ता योग रहितत्वात् ज्ञानपदं नित्य असंकुचित ज्ञानैक आकारम् आह। तेन कदाचित् संकुचित ज्ञानत्वेन मुक्ताः व्यावृत्ताः। अनन्तपदं देशकाल वस्तु परिच्छेद रहितं स्वरूपम् आह। सगुणत्वात् स्वरूपस्य स्वरूपेण गुणैश्च आनन्त्यम्। तेन पूर्वपदद्वय व्यावृत्तकोटिद्वय विलक्षणाः सातिशयस्वरूपस्वगुणाः नित्याः व्यावृत्ताः विशेषणानां व्यावर्तकत्वात्। ततः सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यनेन वाक्येन जगज्जन्मादिना अवगतस्वरूपं ब्रह्म सकलेतरवस्तु विसजातीयमिति लक्ष्यते इति न अन्योन्याश्रयणम्। अतः सकल जगज्जन्मादि कारणं निरवध्यं सर्वज्ञं सत्यसंकल्पं सर्वशक्ति ब्रह्म लक्षणतः प्रतिपत्तुं शक्यते इति सिद्धम् इति अधिकरणं समाप्तम्। अत्र पूर्वपक्षिभिः अन्योन्याश्रय दोषः प्रतिपादितः एकत्र। हम्म। कथं? पूर्वप्रतिपन्न आकाराभावः अस्माभिः
तैः प्रतिपादितः। तत्र अस्माभिः उक्तं यतो वा इमानि भूतानि जायन्ते इत्यस्य उपलक्षणभूतानां जगज्जन्मादि जगज्जन्मस्थितिलयानां पूर्वप्रतिपन्न आकारः अस्ति सत्यं ज्ञानम् अनन्तं ब्रह्म इति। एवं। अतः पूर्वप्रतिपन्न आकारस्य सत्वात् विशेषणानि जगज्जन्मस्थितिलय भूतानि उपलक्षणानि ब्रह्म लक्षयन्ति इत्युक्तम्। तत्र तैः खण्डनं कृतम् अन्योन्याश्रयदोषः भवति इति। हम्म। तस्य अन्योन्याश्रयदोषस्य तत्र ते तैः कथितस्य अन्योन्याश्रयदोषस्य खण्डनम् अत्र उच्यते। यतो वा इमानि भूतानि जायन्ते इत्यादि कारणवाक्येन प्रतिपन्नस्य जगज्जन्मादिकारणस्य ब्रह्मणः सकलेतरव्यावृत्तं स्वरूपम् अभिधीयते सत्यं ज्ञानम् अनन्तं ब्रह्म इति। वाक्यमस्ति यतो वा इमानि भूतानि जायन्ते इति आरभ्यते। तत्र इदं वाक्यं कारणवाक्यं, कारणं ब्रह्म इति प्रतिपादितं वाक्यमिदम्, अतः कारणवाक्यम् इत्युच्यते। एवं रूप इदं जगतः कारणमस्ति ब्रह्म इति इमानि उपनिषद् वाक्यानि प्रतिपादयन्ति। तथा प्रतिपन्नस्य जगज्जन्मादि कारणस्य ब्रह्मणः जगतः सृष्टिस्थितिप्रलयानां कारणं ब्रह्म इति प्रतिपादयित्वा तस्य सकलेतरव्यावृत्तं स्वरूपं तस्य ब्रह्मणः सकलेतरव्यावृत्तं ब्रह्म व्यतिरिक्तस्य सर्वस्यापि मिथ्यात्वं प्रतीयते। एवं। अतः सर्वेषां लोके विद्यमानानां सर्वेषां वस्तूनां व्यावृत्तिस्तावत् ब्रह्मणः क्रियते अनेन सत्यं ज्ञानम् अनन्तं ब्रह्म इति वाक्येन। हम्म। सकलेतर व्यावृत्तिस्वरूपम् उच्यते अनेन वाक्येन। तत्र पृथक् पृथक् उच्यते सत्यपदं किं, ज्ञानपदं किं, अनन्तम्। अनन्तपदं किम् इति उच्यते। हम्म। सत्यं नाम किं? तत्र सत्यपदं निरूपाधिकसत्तायोगी ब्रह्म आह। तेषां खण्डनं तु वक्तव्यमस्ति खलु। तैः किम् उच्यते? सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यत्र ब्रह्मणः निर्गुणत्वं तत्र प्रतिपाद्यते तैः। हम्म। असत्याद् व्यावृत्तं, जडाद् व्यावृत्तं, परिचिन्नाद् व्यावृत्तम् इति तैः उच्यते। हम्म। अस्माकं सिद्धान्ते पश्यन्तु, सत्यपदं निरूपाधिकसत्तायोगी ब्रह्म आह। निरूपाधिकसत्तायोगी अर्थात् अविकारभूतं विकाररहितं वस्तु ब्रह्म, स्वाभाविकतया विकाररहितं वस्तु ब्रह्म इति निरूपाधिकसत्तायोगी ब्रह्म आह। अनेन किं ज्ञायते? अचेतनपदानि अचेतनवस्तूनि विकारास्पदानि, तत्संस्पृष्टः चेतनः अचेतनपदैः सह संस्पृष्टः अस्ति चेतनः। अचेतनपदार्थाः के? इदानीं शरीरमस्ति, शरीरं तु अचेतनं, तत्संस्पृष्टः अस्ति चेतनः। सर्वदा शरीरेण सम्बन्धः अस्ति खलु चेतनस्य, बद्धजीवस्य। हम्म। इदानीं बद्धजीवः अस्ति, अहमस्मि, एवं। अहं श्रीकान्ताख्यः आत्मा। आम्। इदं शरीरम् अचेतनं शरीरम्। आम्। अनेन शरीरेण सह मम सम्बन्धः अस्ति खलु। एवं।
अतः तत्संसृष्टश्च चेतनः। ओके। चेतनश्च विकारास्पदं सत्यपदेन निरूपाधिकसत्तायो हि ब्रह्म आह। हम्म। तेन विकारास्पदम् अचेतनम् अच्छा। अचेतनस्य व्यावृत्तिः भवति। हाँ। तत्संसृष्ट संसृष्टः चेतनश्च व्यावृत्तिर्भवति। चेतनः हम्म। कः? बद्धजीवः। बद्धजीव। बद्धजीवश्च व्यावृत्तिः बद्धजीवस्य व्यावृत्तिः प्रतिपादिता। हम्म। नामांतर भजनार्ह अवस्थांतर योगेन तयोः निरूपाधिक सत्तायोः रहितत्वात्। कथं? निरूपाधिक सत्तायोगी ब्रह्म इति प्रतिपादनेन अचेतनस्य तत्संसृष्ट चेतनस्य च व्यावृत्तिः कथं भवति इति चेत् तत्र उच्यते नामार्ह भजनार्ह नामांतर भजनार्ह भिन्न भिन्न नामांतराणि भिन्न भिन्न नामानि वर्तन्ते। हाँ। कस्य? बद्धजीवस्य। बद्धजीव। अवस्थान्तरयोगेन बह्व्यः अवस्थाः वर्तन्ते। बालत्व, युवत्व, हाँ, स्थविरत्व, एवं एवं एवं। स्थविरत्व रूप अवस्थाः वर्तन्ते। हाँ। एवमेव अचेतनान्यपि बहूनि अवस्थानि प्राप्नुवन्ति। घट, मकुट, कुड्य एवं रूपेण तयोः निरूपाधिकसत्तायोगरहितत्वात्। अतः अचेतनानि वा भवतु अथवा चेतनः वा भवतु निरूपाधिकसत्तायोगत्वं तेषां न भवति। विकाररूपत्वात् सर्वदा विकारास्पदत्वात् निरूपाधिकसत्तायोगी इति वक्तुं न शक्यते। ज्ञानपदं नित्य असंकुचित ज्ञानैक आकारमाह। ज्ञानपदं ज्ञानमिति यत् पदमस्ति श्रुतिवाक्ये हम्म। द्वितीयं पदं तस्य पदस्य अर्थः उच्यते नित्य असंकुचित ज्ञानैक आकारमाह। अस्माकमपि ज्ञानमस्ति। तच्च ज्ञानं संकुचितं ज्ञानम्। हाँ। अस्माकं ज्ञाने संकोचः अस्ति एव। हाँ। संकुचितं ज्ञानम्। असंकुचितज्ञानं तावत् अस्माकं कदा भवति? भगवतः संकल्पेन हाँ। मुक्तावस्थायां भवति। ओके। तत्रापि भगवतः संकल्पेनैव भवति। नित्य असंकुचित ज्ञानं तावत् मुक्तानामपि न भवति। हम्म। असंकुचित ज्ञानं भवति भगवतः संकल्पात्। अस्माकं संकुचितं ज्ञानं मुक्तानां ओ। तावत् असंकुचितं ज्ञानं। हाँ, भगवत संकल्प है ये। भगवतः संकल्पात् असंकुचितं ज्ञानं। ओके। यद् असंकुचितं ज्ञानम् अस्ति तद् भगवतः संकल्पादस्ति। हाँ। तस्य तावत् नित्य असंकुचितं ज्ञानं हाँ हाँ, स्पष्टम। ज्ञानैक आकारम्। अतः सर्वदा धर्मिस्वरूपं ज्ञानं तस्य अस्ति। हाँ। तेन कदाचित् संकुचितज्ञानत्वेन मुक्ताः व्यावृत्ताः। कदाचित् मुक्तानां तावत् पूर्वं यदा बद्धदशायाम् आसन् ते मुक्ताः हाँ, संकोचित। तदानीं तावत् तेषां संकुचितज्ञानमेव आसीत्। हम्म। ततः परमेव असंकुचितज्ञानं। हाँ, एवं। भगवतः तावत् सर्वदा असंकुचितं ज्ञानमेव। हाँ हाँ, नित्य एवं। असंकुचितज्ञानमेव। मुक्तानां पूर्वं संकुचितं ज्ञानं पश्चात् असंकुचितं ज्ञानम् एवं। इति पूर्वं संकुचित ज्ञानवतां मुक्तानां व्यावृत्तिरस्ति ज्ञानपदेन। हाँ हाँ। अतः ब्रह्म ब्रह्मणः मुक्तानाम् अपेक्षया वैलक्षण्यम् अस्ति।
एवं सत्यम्। अनन्तपदं देशकालवस्तुपरिच्छेदरहितं स्वरूपम् आह अस्मिन् देशे वर्तते, अस्मिन् काले वर्तते, अस्मिन् वस्तुनि वर्तते इति वक्तुं न शक्यते। सगुणत्वात् स्वरूपस्य ब्रह्मणः गुणत्वं सम्भवति। सगुणं ब्रह्म स्वाभाविकतया सगुणं ब्रह्म कल्याणगुणैः ब्रह्म ब्रह्म कल्याणगुणैः पूज्यन्ते, कल्याणगुणैः पूज्यते, कल्याणगुणैः सह ब्रह्म अस्ति। स्वरूपेण गुणैश्च आनन्त्यं स्वभावतया बहूनि बहवः गुणाः ब्रह्मणः सम्भवन्ति इत्यतः ब्रह्म असंख्येय कल्याण गुणानां स्वरूपभूताः स्वरूपभूतमस्ति। पूर्वपदद्वय व्यावृत्तकोटिद्वय विलक्षणाः सातिशय स्वरूप स्वस्वरूप गुण स्वस्वरूप स्वगुणाः नित्याः व्यावृत्ताः। ब्रह्मणः कल्याणगुणाः सर्वदा वर्तन्ते इत्यतः स्वाभाविकतया असंख्येय कल्याण गुण परिपूर्णः परमात्मा इत्यतः पूर्वपदद्वय व्यावृत्तकोटिद्वय बद्धानामपेक्षया विलक्षणः मुक्तानामपेक्षया विलक्षणः यः नित्यः अस्ति तस्य नित्यस्यापि तस्य नित्यस्य व्यावृत्तिः अनेन पदेन क्रियते अनन्तपदेन। अतः सत्यं ज्ञानम् अनन्तम् इति पदत्रयमस्ति। सत्यपदेन बद्धाना बद्धजीवानां व्यावृत्तिः बद्धजीवादपेक्षया भिन्नः भिन्नं ब्रह्म। ज्ञानपदेन मुक्तजीवानामपेक्षया भिन्नं ब्रह्म। अनन्तपदेन नित्यजीवानामपेक्षया भिन्नम् इति प्रतिपाद्यते। अतः सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यनेन वाक्येन जगज्जन्मादिना अवगतस्वरूपं ब्रह्म ब्रह्म जगतः सृष्टिस्थिति लयञ्च करोति इति जगत्कारणस्वरूपं तत्र प्रतिपादितं। तस्य ब्रह्मणः सकलेतर वस्तु विसजातीयम् इदं ब्रह्म सर्वेषां वस्तूनाम् अपेक्षया विलक्षणम् इति तत्र प्रतिपाद्यते सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यनेन वाक्येन। अतः न अन्योन्याश्रयणम् अतः द्वयोः अन्योन्याश्रयदोषः नास्ति। अतः सकल जन्म जगज्जन्मादि कारणं निरवध्यं सर्वज्ञं सत्यसंकल्पं सर्वशक्ति ब्रह्म लक्षणतः प्रतिपत्तुं शक्यते इति सिद्धम्। अतः ब्रह्मणः अतः जन्मादयः विशेषणत्वेन उपलक्षणत्वेन च ब्रह्म लक्षयन्ति इति एवं सिद्धान्तितम्। अनन्तरम् अत्र ये तु निर्विशेष वस्तु जिज्ञास्यम् इति वदन्ति इति अद्वैतिनः खण्डनमस्ति। सर्वेषु अधिकरणेषु हाँ अन्तिमे श्रीभाष्यकाराः अद्वैतिनः खण्डनमपि तत्र कृतवन्तः। तेषां पक्षे इदं न सङ्गच्छते इति तत्र प्रतिपादितमस्ति। हाँ तद् अस्माकं नापेक्षते, तस्य खण्डनं तावत् नापेक्षते। हाँ अधिकरणस्य सारभूतः विषयः इदमेव। हाँ अतः जन्माद्यधिकरणे लक्षणमुक्तम्। एतावता अस्य अस्याः कक्षायाः समाप्तिः भवति। श्वः प्रथमः प्रतिपत्ति इत्यतः पाठः न भवति। परश्वः एवं सार्धषड्वादनवेलायां शास्त्रोनित्वादिकरणं पठामः। एवं धन्यवादः। धन्यवादः।